सीता रामचन्द्रो देवता अनुश्रुपछन्दः सीताशक्तिः श्रीमद् हनुमानकीतं श्रीरामचन्द्रपीर्थते रामरक्षास्त्रो त्रिजपि वियोगः अथ ध्यानं ध्यायी राजानुबाहुं धृतशरघनुषा पद्धपद्मासनसं सीतं नवकमलदल स्वगीतं वामाकारोडसीता मुखकमलमिलल्लोचनं नीलदाभं नानालङ्कारदितं ददतमुरुजटामण्डलं रामचन्द्रम् इति ध्यानं चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं एक पुंसा महापातकनाशनं धात्वा नीलश्यामं रामं राजीवलोचनं जाने लक्ष्मणौपीतं जटामुकुटमण्डितं सापूरधनुर्बाणं पाणिनक्तं चलान्तकं स्वलीलया जगत् पातु आविर्भूतव जं गिरुं रामरक्षापटे प्राज्ञा पापगुनि सर्वकामदा शिरो मे राघव पातु ध्यालन्दशिरतात्मजी ध्यानं धानं पातुमकत्रा मुख सौ जिम्हाद्याद्व्या पात कंठम भरत पंडित स्कंधो दिव्या पाजो भगनेशकार करो सीतापति पात हृदय जाम दुशी मध्यम पात खनदी नाभीजाशय सुग्रीवेश सप्तमी हलवत्भु गुरुरगुत्तम पातु रक्ष जीदशमुकान्तक पादौ विभिषनशीत पातुरायखिलम्बौ एतारामबलोपेतादल एतारामबलोपेता रक्षाय सुकृतिपटेत् सच्चिरायु सुखी पुत्री विजयी विनयी भवेत् विजयी विनयी भवे विजयी विनयी श्रीस्वामी समर्थमहाराज अवधूतचिन्तना श्रीगुरुदेव श्रीमहाकालीश्वरी साहे श्री अम्बाताम्बा माता Barat Mataki selamat pagi, selamat pagi, selamat pagi, Desa pagi, selamat pagi, selamat pagi, selamat pagi,